देशमुश्रेजान् भवति जाजमानः गन्धीरासः कपदं नजन्ति साधुजो मनसा देवजन्तः साङ्गाग साधुधाग समाहनाग सपरिवाराग सर्वालङ्कारभूषिताय आपरुद्धारणोटकभैरवस्वामिने नमः दिव्यमङ्गलवस्त्रं समर्पयामि नमः स्वाहा पुष्पावती प्रसोपती फलनीरफलावत अश्वाजिमसदित्वरीर्वीरथः पारकृष्णवः पुष्पमालिकां समर्पयामि नमः स्वाहा मधुमाता ऋताजते मधुक्षरन्ति सिन्धवः आद्धीर्नः सम्पोषधीः मधुमत्तमतोषसि मधुमत्तार्थ्यपुंवृतः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः माद्धीर्गावो भवन्तु नः मधु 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 अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा अमृतं भवतु अपस्ताक्षजानां एकीकरणं ताम्बूलं यो दीक्षामतिरेचयति ताहं प्रचलन्ति सप्तवैः गृह्णाः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षा वरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति साङ्गागसाधुधागसपाहनाग सपरिवाराय सर्वालङ्कारभूषिताय सर्वाभीष्टप्रदायकाय श्री आवरुद्धारणपटुकभैरवस्वामिने नमः गन्धपुष्पाक्षरकुङ्कुमफलताम्बूलसहिता महापूर्णाहुतिं समर्पयामि नमः स्वाहा